जय जय जगदेकमातः जगत्सृष्टिरक्षाविनाशैकदक्षे कृतानाथरक्षे निरस्ताखिलाशस्तहस्ताम्बुजप्रस्तुतास्तोकशस्तप्रशस्ते कवीशप्रशस्ते नितान्तप्रशान्तातिकान्ताच्छनेत्रान्तपर्यन्तविश्रान्तकारुण्यतारुण्यसत्कान्तिसन्तानसान्तत्यतन्तन्यमानात्म पादाम्बुजाताश्रितानन्तसन्तोषपूरे वरे दुर्वहाखर्वगर्वान्धकारप्रसारप्रभावाभिमर्दान्धितोदग्रमत्तेभराजाभदुर्मार्गदुर्मान सर्वस्वनिर्वापणाखण्ड चण्डाङ्कुशीभूतनव्यातिकौशल्य सौशील्य सम्भावना भावितोदात्तदिव्यानुलापे विराजत्कलापे सहस्रांशु शीतांशु रूपाक्षि युग्मप्रभा भूरि सम्भार सञ्चार सम्पादिता हर्निशस्यूत वारावळी श्लिष्टपक्षद्वयीमासनानाऋतुस्फीत दीप्तायनाब्दादिकालस्वरूपे सुरूपे जगन्मान्यधन्यावली नित्यपेपीयमानानवद्यातिहृद्योरुसङ्गीतसाहित्यसौहित्यपीयूषमाधुर्यधौरेयवक्षोरुहाभोग विभ्राजमानाब्जसूतिप्रिये काव्यगीतिप्रिये बन्धुरामोदराजीवसौन्दर्यसौन्दर्यशस्यास्य कान्तिच्छटापूरमारन्दधारा विनिर्मज्जनौत्कण्ठ्यनानट्यमानोद्भटेन्दिन्दिरामन्द सन्दोहशङ्काकरोदार नीलालके विस्फुरज्जालके मोक्षलक्ष्मी प्रवेशक्रियोद्यत्कपाटे युगातङ्कसङ्केतसुभ्रूलता बन्धितभ्रूकुटीराजिते दिव्यमन्दस्मितभ्राजिते दन्तमुक्ताफलादभ्रशुभ्रप्रभानासिका हैमभूषा विशेषोल्लसत्पद्मरागप्रभायुग्मसम्मिश्रणामर्षजञ्जन्यमानातिवैचित्र्यविद्योतितारक्तशोभाधरे मञ्जुलश्रीधरे वेदवेदाङ्गविद्वत्प्रकाण्डोत्करोद्दण्डपाण्डित्यशौण्डीर्यकुण्ठीकृतिस्तोम्यवाचा विशाले सुशीले कले बुधगणविनुतार्कपुर्यालयाध्याश्रिते सज्जनौघश्रिते दुस्तरात्यन्तकालुष्यकान्तारविस्तारनिर्मूलनारम्भसंरम्भपारश्वधोदग्रधारायितोद्यत्प्रपूतानसूयाभिधेये दयाश्रीविधेये लसन्मन्नवाख्यातिविख्यातमुख्यान्वयक्षीररत्नाकरस्फारगर्भान्तरोत्तालवीचीमतल्लि समुद्भूतशीतांशुरेखे सुरेखे समस्ताब्जजाताण्डभाण्डप्रकाशैकदीपप्रभे विश्वसान्द्रप्रभे प्राक्तपःक्लेशनिर्वेशसंवेशदानन्दजावेश नागेशपादारविन्दद्वयाराधनामन्ददिव्यासवाश्रान्तपानैकतानाळिनीभूतशीताद्रिजाते सुजाते सतीरत्नरङ्गाम्बिका स्निग्धसीतापति प्रेमवित्तैकभूमे प्रभावैकसीमे त्रिलोकैकसौन्दर्यसौभाग्यसाम्राज्यसिंहासनारूढदेदीप्यमानामरागण्यपुण्यावलीगण्यलावण्यलक्ष्मीविलासाश्रये दीनदत्ताश्रये नूत्नसन्तप्तजाम्बूनदोद्दामशोभाविलुण्ठाकचाम्पेयसौरभ्यपूरोद्वमद्दिव्यदेहे विदेहे नमत्साधुसङ्कष्टजीमूतसम्पातनिर्धूनना पूर्ववातूलिके कुङ्कुमश्रीमनोज्ञालिके प्रतिदिनबहुदूरदेशागतानेकसद्भक्तसङ्घाततोष्टूयमानाद्भुतश्रीविशेषावहोद्वेलदिव्यानुभावे सुभावे सदानन्यभक्तिप्रपत्यादराबद्धकन्यास्वरूपाश्रिताशेषदेवाङ्गना पूजनानन्दिते लोकसंवन्दिते प्राणशक्तिस्वरूपप्रविष्टाखिलप्राणिजालान्तराळे कराळे सदा मोहनिद्रादरिद्राणदिव्यानुभूतिप्रदानप्रधानाकृते जङ्गमस्थावराखण्डविश्वाकृते। निस्तुलप्रस्तवस्त्याननैर्मल्यगाम्भीर्यधुर्यात्मवात्सल्यवाराशि वीची समीचीन दोला सुखान्दोलन प्रोल्लसद्विश्वसौभ्रातृसत्सूत्रसम्बद्ध नानापथायात नानाकुलोद्भूतमर्त्योत्करे मोक्षसम्पत्करे मौनमुद्रा समध्यापिताखण्डतत्त्वावबोधे सुबोधे बुधे तर्ककार्कश्य दुर्ज्ञेय वाग्दन्तुरानेक वेदान्तवादेषु सिद्धान्तभाषे सुभाषे सदा बाल्यतारुण्यवार्धक्यजुष्टैस्तनूजैः समङ्खेलसेहेलया मालया मालती मल्लिकादिप्रसूनावली प्रोतया विस्फुरत्कम्भुकण्ठाभिरामे धरामण्डलोत्तीर्णलीलारमे चण्डिकाराजराजेश्वरीत्यादि नानाभिधानैः सदा धीरवारैर्मुदा ध्यायसे निस्तनुर्निर्गुणा निष्क्रिया निर्ममा चापि लोकोद्धृतिस्वीकृतोदात्तमर्त्याङ्गना विग्रहा राजसे मूर्तिमद्ब्रह्मविद्येति योगीश्वरैर्गीयसे येन भक्तिप्रपन्नेन चित्ताम्बुजा ते सकृत्स्मर्यसे तस्य जिह्वाञ्चलाञ्चन्महारङ्गदेशे नटेद्वाक्सति तस्य चेटी भवेदिन्दिरा तस्य नाको भवेदेव विश्वम्भरा सोऽयमालोकते सर्वबाधाश्च सामोदगाधाः सदा चेतना चेतनेषु स्फुरन्तीं प्रपश्येदयं त्वामहो हन्त किं वा प्रलापैः वृणीते स्वयं मुक्तिकान्ता च तं देवि मां रक्ष सर्वेश्वरेशे समस्तस्वरूपे महासिद्धिरूपे जगन्मातः अम्बाम्बिके रक्ष मां रक्ष मां।